शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणी पातु वदनं वेदवाहनः जिह्वा मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु बाहू मे पातु रश्मिमान् हस्तौ दिनेशः पातु पातु वक्षः सतां पतिः मध्यं पातु सप्ताश्वो जठरं पातु भानुमान् कटिं पातु सवित्र मे पूरू पातु दिवाकरः जानुनी पातु मार्तण्डो जङ्घे पातु प्रभाकरः गुल्फौ पातु सहस्रांशु पादौ पातु जगत्पतिः एतन्मुकुटसंयुक्तं कवचं सर्वदुःखहं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणी पातु वदनं वेदवाहनः जिह्वा मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु बाहू मे पातु रश्मिमान् हस्तौ दिनेशः पातु पातु वक्षः सतां पतिः मध्यं पातु सप्ताश्वो जठरं पातु भानुमान् कटिं पातु सवित्र मे पूरू पातु दिवाकरः जानुनी पातु मार्तण्डो जङ्घे पातु प्रभाकरः गुल्फौ पातु सहस्रांशु पादौ पातु जगत्पतिः एतन्मुकुटसंयुक्तं कवचं सर्वदुःखहं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणी पातु वदनं वेदवाहनः जिह्वा मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु बाहू मे पातु रश्मिमान् हस्तौ दिनेशः पातु पातु वक्षः सतां पतिः मध्यं पातु सप्ताश्वो जठरं पातु भानुमान् कटिं पातु सवित्र मे पूरू पातु दिवाकरः जानुनी पातु मार्तण्डो जङ्घे पातु प्रभाकरः गुल्फौ पातु सहस्रांशु पादौ पातु जगत्पतिः एतन्मुकुटसंयुक्तं कवचं सर्वदुःखहं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते।
शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणी पातु वदनं वेदवाहनः जिह्वा मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु बाहू मे पातु रश्मिमान् हस्तौ दिनेशः पातु पातु वक्षः सतां पतिः मध्यं पातु सप्ताश्वो जठरं पातु भानुमान् कटिं पातु सवित्र मे पूरू पातु दिवाकरः जानुनी पातु मार्तण्डो जङ्घे पातु प्रभाकरः गुल्फौ पातु सहस्रांशु पादौ पातु जगत्पतिः एतन्मुकुटसंयुक्तं कवचं सर्वदुःखहं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणी पातु वदनं वेदवाहनः जिह्वा मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु बाहू मे पातु रश्मिमान् हस्तौ दिनेशः पातु पातु वक्षः सतां पतिः मध्यं पातु सप्ताश्वो जठरं पातु भानुमान् कटिं पातु सवित्र मे पूरू पातु दिवाकरः जानुनी पातु मार्तण्डो जङ्घे पातु प्रभाकरः गुल्फौ पातु सहस्रांशु पादौ पातु जगत्पतिः एतन्मुकुटसंयुक्तं कवचं सर्वदुःखहं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते।